शैलेन माणिक्यं मौक्तिकन्न गजे गजे साधवो नहि सर्वत्र चन्दनन्न वने वने। अयि सुरभारती समुपासकाः संस्कृतानुरागिणः प्रियाः श्रोतारः नमस्कारः। संस्कृतसाप्ताहिकी इत्येतस्मिन् कार्यक्रमे भवतां सर्वेषां हार्दिकं स्वागतम् अभिनन्दनं च। अहं ऋचा झा कार्यक्रमस्य उद्घोषिका उपस्थितास्मि नूतनमङ्कमादाय। आगच्छन्तु सर्वप्रथमं शृण्मः साधना शर्मणा प्रस्तुतम् अद्यतनं सुभाषितम्। परो अपि हितवान् बन्धुः बन्धुः अपि अहितः परः अहितः देहजः व्याधिः हितम् आरण्यमौषधम्। अहो सुन्दरं सुमधुरं च। प्रियमित्राणि, अग्रे सरामः सम्प्रति प्रसङ्गप्रभागं प्रति, यत्र सुमधुरस्वरेण गायति अस्मदीयः सहयोगी नरेन्द्रदत्तसेमवालः। प्रातः स्मरामि ललिता वदनारविन्दम् बिम्बाधरम् पृथुलमौक्तिकशोभिनाकम् आकर्णदीर्घनयनम् मणिकुण्डलाढ्यम् मन्दस्मितम् मृगमदोज्ज्वलभालदेशम्। कर्णप्रिया सुमधुरा वाणी। अयि सम्मान्याः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विक वृत्तान्तः। साम्प्रतं साप्ताहिकी वार्ताः आदाय उपस्थिता अस्ति अस्मदीया सहयोगिनी मुदिता वेतालः। केन्द्रीय लोकनिर्माण विभागस्य सहायक कार्यकारी अभियन्त्रिणाम् एकं समूहं सम्बोधयन्ती राष्ट्रपतिः द्रौपदी मुर्मुः प्रोक्तवती यत् भवनानि, मार्गाः, अन्याश्च आधारभूत संरचनाः स्थिराः, ऊर्जाकुशलाः, पर्यावरण अनुकूलाश्च भवेयुः। भाजपा दलेन लोकसभा निर्वाचनाय ओडिशा पंजाब राज्ययोः प्रत्याशिनाम् उद्घोषणा कृता। गुरुवासरे विहिते उपवेशने घोषणेयं सञ्जाता। बिहार महासंयुत्याम् आसन संविभाजने सहमतिः जाता। शुक्रवासरे औपचारिकी घोषणा कृता। यूक्रेनस्य विदेशमन्त्री दिमित्रो कुलेबा इत्येषः विदेशमन्त्री डॉक्टर जयशंकरस्य निमन्त्रणम् अधिकृत्य भारतस्य द्विदिवसीय आधिकारिक यात्रायां नवदिल्ल्यां समागतः। यात्रा अवधौ देशद्वयेन महत्वपूर्ण विषयेषु चर्चा कृता इति वार्ताः। अयि संस्कृत सेवारताः प्रियाः श्रोतारः, साप्ताहिकी वार्तानन्तरं पुनः उपस्थिताहं ज्ञान विज्ञान प्रभागान्तर्गतम् एकं साक्षात्कारम् आदाय। अस्माभिः साकं संवादाय उपस्थितो अस्ति अस्माकं सहयोगिना पुनीत त्रिपाठिना सह श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य सर्वदर्शनस्य विभागाध्यक्षः डॉक्टर प्रभाकर प्रसादः। श्रोतारः, आकाशवाण्याः प्रसार्यमाणस्य संस्कृत साप्ताहिकीति कार्यक्रमस्य ज्ञान विज्ञान विभागे अत्र अस्माभिः सह उपस्थिताः सन्ति श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य सर्वदर्शन विभागाध्यक्षाः डॉक्टर प्रभाकर प्रसाद महाभागाः। आचार्यः, आकाशवाणी पक्षतः अहं पुनीत त्रिपाठी भवन्तं प्रणमामि, स्वागतं करोमि। धन्यवादः। अस्तु आचार्य, ज्ञानाभिवर्धनात्मके प्रभागे प्रथमः प्रश्नः अयं वर्तते
यत् विभिन्नेषु दार्शनिकग्रन्थेषु भवान् मोक्षस्य भावं कीदृशम् अन्वेषयति? किं सर्वेषु दर्शनेषु आनन्दस्य अन्तिमपरिणतेः मोक्षस्य प्रावधानं समानमेव अस्ति उत वा भिन्नम्? यं वैश्वसन्तमनुविश्वसयश्वसन्ते यञ्चेकितानमनुचित्तय उच्यकन्ते भूमण्डलं सर्षपायति यस्य मूर्ध्ने तस्मै नमो भगवते सुसहस्रमूर्ध्ने। अहमत्र ज्ञानविज्ञानचर्चासत्रे आहूतः इति भवतां कृते आदौ धन्यवादान् वितनोमि। अयं भवतां प्रश्नः सामयिकः अस्ति। दर्शनशास्त्राणाम् अन्तिमं लक्ष्यमस्ति मोक्षप्रतिपादनं। तत्र मोक्षविषये ऐक्यमस्ति वा न वा इति। मोक्षस्य आनन्दरूपता सर्वैः दार्शनिकैः स्वीक्रियते न वा इति। अस्य तु यद्यपि अन्ततो गत्वा सर्वेषां तात्पर्यम् एकत्र अस्ति इति वक्तुं शक्यते, तथापि प्रक्रियादशायां भेदाः सन्त्येव। तत्र वैदिकदार्शनिकाः केचन दुःखध्वंसरूपत्वं मोक्षस्य स्वीकुर्वन्ति, अन्ये आनन्दरूपत्वं स्वीकुर्वन्ति। तत्र न्यायने साङ्ख्ययोगनये च मोक्षस्य दुःखध्वंसत्वमेव आनन्दरूपत्वं नोक्तम्, परन्तु वेदान्तने तु मोक्षस्य आनन्दरूपत्वम् अङ्गीक्रियते। अतः प्रक्रियादशायां भेदः अस्ति। अत्र इदमत्र विचारणीयम्। न्यायदर्शने ज्ञानाधिकरणम् आत्मा इति स्वीक्रियते। आत्मनः ज्ञानाधिकरणत्वात् अतः आत्मा चेतनः। आत्मा चेतन एव, परन्तु मोक्षावस्थायाम् आत्मनि किमपि ज्ञानं नास्ति। दुःखानां ध्वंसो भवति, एकविंशतिप्रकारकदुःखानां ध्वंसो भवति। अतः दुःखध्वंसस्य मोक्षावस्थायां नैयायिकाः स्वीकुर्वन्ति। परन्तु वेदान्तदर्शने तावत् आत्मनः सुखरूपत्वम् अङ्गीक्रियते। मोक्षावस्थायाम् आत्मनः सुखरूप आत्मनः स्थितिः सर्वदा स्वीक्रियते। साङ्ख्ययोगानां मते यद्यपि आत्मनः ज्ञानरूपत्वमेव स्वीक्रियते, परन्तु सुखरूपत्वं नोक्तम्। अतः साङ्ख्यदर्शने आत्मनः लक्षणमिदमुक्तमस्ति, नित्यशुद्धबुद्धमुक्तस्वभावः आत्मा इति। अतः नित्यत्वात् शुद्धत्वात् मुक्तत्वात् वस्तुतः आत्मनि किमपि दुःखं नास्ति। तथापि अविवेकादेव दुःखं बुद्धिनिष्ठं दुःखादिकम् आत्मनि भासते। अतः आत्मा दुःखी इति मनुते। मोक्षावस्थायां तु त्रैकालिकदुःखध्वंसयति, सम्पूर्ण दुःख अत्यन्ताभाविसति। आत्मा दुःखध्वंस उपहित आत्मा सर्वदा तिष्ठति। अतः दुःखध्वंसात्मकत्वं मोक्षावस्थायां स्वीक्रियते। परन्तु वेदान्त दर्शनस्य अयं विशेषः, अत्र आत्मनः सुखरूपत्वम् अङ्गीक्रियते। अयमेव भेदः। यद्यपि अन्ततो गत्वा सर्वेषां वैदिकदर्शनानाम् एकमत्वं वक्तुं शक्यते, क्वचित् दार्शनिकैः एवं प्रतिपादितं च। अतः उदयनाचार्यैः स्पष्टं प्रतिपाद्यते, न ग्राह्यभेदमवधूय धियोऽस्ति वृत्तिः तद्भादने बलिनि वेदनये जयश्रीः नो चेदनित्यमिदमीदिशमेव विश्वं तथ्यं तथागतमतस्य तु कोऽवकाशः। तथागतमतमिति माध्यमिकानां मतं। माध्यमिकाः सर्वं क्षणिकमिति स्वीकुर्वन्ति। अतः तन्मते शून्यमेव वास्तविकम्। अतः तन्मते किमपि नास्ति, मोक्षावस्थायां किमपि न भासते, सर्वं क्षणिकमस्ति तन्मते। अस्माकं मते तु एकं स्थिरतत्त्वमस्ति, तस्य आत्मा पुरुषः परमात्मा ब्रह्म इति विभिन्नपदैः प्रयोगः तत्तद्दार्शनिकैः क्रियते। महान् प्रबन्धः अस्ति, वक्तुं शक्यते, परन्तु समयाभावात् अत्रैव उपरम्यते। अग्रे विचारयिष्यामः। सुन्दरं प्रतिपादितं भवता। सम्प्रति गुरुवर्य अपरा जिज्ञासेयम् अस्ति यत् वैदिकज्ञानावधौ उपनिषत्सु व्याख्यायितस्य ज्ञानस्य अनन्तरम् अपि किमर्थं जैनबौद्धदर्शनानां सदृशानाम् उत्पत्तिः जाता? किम् उपनिषत् ज्ञानं क्लिष्टमासीत् उत वा अन्यं कारणमासीत् एतत् पृष्ठे? समीचीनः प्रश्नः। वैदिकदार्शनिकैः सर्वं सम्यगेव प्रतिपादितमस्ति, अत्र सन्देहो नास्ति। उपनिषत्सु आत्मतत्त्वं प्रतिपादितमस्ति, तस्य आत्मतत्त्वस्य याथार्थ्यज्ञानेन मोक्षः भवति। एतत् मोक्षार्थं विविधानां भक्तिमार्गस्य कर्ममार्गस्य ज्ञानमार्गस्य च उल्लेखः तत्र उपनिषत्सु उपदेशः दृश्यते। तथापि एवं स्थितोऽपि जैनदार्शनिकैः बौद्धदार्शनिकैश्च किमर्थं वैदिकं मतं त्यक्तम् इति भवतां प्रश्नस्य आशयः।
अत्र उच्यते यद्यपि वैदिकदार्शनिकं पूर्णतः प्रामाणिकमेव, वैदिकदार्शनिकैः सम्पूर्णवेदभागस्य प्रामाण्यं स्वीकृत्य अग्निशोमीयं पशुमालभेत इति वाक्यमस्ति। अग्निशोमीयं पशुमालभेत इति वाक्यस्य पशुयागे तात्पर्यं स्पष्टं प्रतीयते। एतदङ्गीकृत्य वैदिकहिंसायाः हिंसात्वं न स्वीक्रियते, वेदभिन्नहिंसास्त्रस्य हिंसात्वं स्वीक्रियते। अतः तैः एतदङ्गीक्रियते। यद्यपि अहिंसा परमः धर्मः अस्ति, अहिंसायाः धर्मत्वं तु स्वीक्रियते, परन्तु वैदिकहिंसायाः हिंसात्वं नास्ति इति वैदिक दार्शनिकानाम् आशयः। यतः धर्मस्य ब्रह्मणस्य च वेदैकवेद्यत्वम् अङ्गीक्रियते। वैदिकदार्शनिकैः वेदवाक्येन यागादयः प्रतिपादिताः, यागादिषु क्वचित् हिंसादिकं यद्यपि दृश्यते तथापि तेषां प्रामाणिकत्वमेव। यतोहि इति कर्तव्यतांसे तत्र हिंसा प्रवर्तते, इति कर्तव्यतांसे एव, न तु साधनांशे हिंसा। अतः तत्र पापत्वं नास्ति, अशुद्धवेचेन्न शब्दात् इति ब्रह्मसूत्रमपि अत्र प्रमाणम्। अतः परन्तु जैनाः हिंसायाः प्रामाण्यं कथमपि नाङ्गीकुर्वन्ति, अतः एतन्मतं त्यक्तम्। यद्यपि सारल्येन प्रतिपादनम् उपनिषत्सु अस्त्येव, सर्वे वेदा यत्पदमामनन्ति इति सम्पूर्णवेदवाक्यानाम् एकवाक्यत्वं वेदेनैव ज्ञायते, वेदेनैव प्रतिपाद्यते। अतः वेदस्य एकस्यापि वाक्यस्य अप्रामाण्यं वक्तुं न शक्यते। अग्निशोमीयं पशुमालभेत इत्यादि वाक्यानपि प्रामाण्यम् आश्रित्य हिंसायाः, वैदिकहिंसायाः धर्मत्वेन स्वीकार्यं। धर्मत्वम् इत्युक्तौ वैदिकहिंसायाः अप्रामाण्यत्वं नास्ति, तथैव कर्तव्यम् इति वैदिकानाम् आशयः। एतद्मतं येषां न रोचते तेषां कृते जैनधर्मस्य प्रादुर्भावः जातः। अतः न कोऽपि विरोधः, वेदमातस्य अप्रामाण्यं कदापि न भवति। गुरुवर्य, अन्तिमः प्रश्नोऽयं वर्तते यत् मानवीयमूल्यानाम् उत्थानाय दर्शनग्रन्थानां कीदृशी भूमिका भवता दृश्यते? किम् एकमेव दार्शनिकग्रन्थमाधृत्य मूल्यानाम् उन्नयनं मोक्षं प्राप्तुं शक्नुवन्ति? जिज्ञासा प्रवृत्तयः जनाः। अयं प्रश्नः समीचीनः। एकेनैव ग्रन्थेनैव मानवमूल्यानां प्रतिपादनं भवति चेत् ग्रन्थान्तराणां किमर्थं प्रवृत्तिः इति प्रश्नस्य आशयः। अत्र उच्यते एतत् समीचीनं। मानवमूल्यानि चेत् अहिंसा, सत्य, अस्तेय, ब्रह्मचर्य, अपरिग्रहाः, एतेषां महाव्रतत्वम्, अर्थात् एतेषां सर्वेषु कालेषु मूल्यत्वम् अङ्गीक्रियते। एतदर्थमेव दयादीनामपि मूल्यत्वम्। एकेनैव ग्रन्थेन अस्य प्रतिपादनं भवति चेत् ग्रन्थान्तराणां कावश्यकता इति प्रश्नस्य इदमुत्तरम् अधिकारिभेदेन व्यवस्था। यद्यपि एकेनैव गीताग्रन्थ अध्ययनेनैव समस्तस्य वेदान्तजातस्य तात्पर्यज्ञानं भवितुमर्हति, तथापि ग्रन्थान्तराणां किमर्थं प्रतिपादितम्? येषां तस्य बोधः न भवति तेषां कृते ग्रन्थान्तराणाम् अपेक्षा अस्त्येव। अतः एव ग्रन्थेषु केचन सूत्रग्रन्थाः सन्ति, केचन भाष्यग्रन्थाः सन्ति, केचन प्रकरणग्रन्थाः सन्ति। अतः यद्यपि तत्त्वम् एकमेव, यया भवेत् पुंसां युत्वस्य प्रत्यगात्मनि सासैव प्रक्रिया स्यात् साध्वी सा चानवस्थिता इति। एकमेव आत्मतत्त्वं, तस्य प्रतिपादनार्थमेव सर्वेषां ग्रन्थानां प्रवृत्तिः सर्वेषां, तथापि अधिकारिभेदेन बहूनां ग्रन्थानां प्रणयनं तत्तद् ग्रन्थकारैः कृतमस्ति, सर्वं प्रामाणिकमेव इति इत्युक्त्वा उपरम्यते। अहमत्र आहूतः इति सर्वेभ्यो धन्यवादाः। कार्यक्रमः प्रमोदाय कल्पते, यतः एवं दार्शनिकविषयस्य संस्कृतजगतः ज्ञानविज्ञान चर्चात्मककार्यक्रमेण संस्कृतस्य दर्शनग्रन्थानां, संस्कृतसाहित्ये निहितानां तत्त्वनिधीनां सर्वत्र प्रचारः भवति। अतः उत्तरोत्तरम् एतादृशकार्यक्रमाः अत्र भवद्भिः प्रवर्तयन्तु इति निवेदयामि। सर्वेभ्यो धन्यवादः। मन्येऽहं यत् अनेन संवादेन भवन्तः सर्वे निश्चयमेव लाभान्वितं भविष्यन्ति। अयि रसिकाः श्रोतारः, आगच्छन्तु संस्कृत दिग्दर्शन प्रभागे, यत्र विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीया सहयोगिनी
सुषमा कुमारी। केन्द्रीय संस्कृत विश्वविद्यालयेन ऐष्मः अखिल भारतीय शास्त्रीय स्पर्धाभिः सहैव कुलपतीनां श्रीनिवास वरखेड़ीवर्याणां मार्गदर्शनेन अखण्ड रामायण पारायणं समायोजितम्। केन्द्रीय संस्कृत विश्वविद्यालय श्री रघुनाथ कीर्ति परिसर देवप्रयागं 10 दिवसीय संस्कृत सम्भाषण शिबिरान्तर्गतं छात्र छात्राणां कंसवध इति नाटकस्य मञ्चनं कृतम्। प्रवर्तमान सत्राय श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये विद्यावारिधि पाठ्यक्रमाणां प्रवेशार्थम् आवेदन पत्राणि समामन्त्रितानि। एवमेव सर्वत्र अविरलं प्रवहतु संस्कृतधारा सन्ततम् इति कामयामहे। अयि संस्कृत समाराधिकाः अधुना कार्यक्रमस्य अग्रे बालवल्लरी प्रभागे बालानां सुखबोधाय आत्मानुरञ्जनाय च निधिः तिवारी प्रस्तौति एकां रुचिकरां कथाम्। नमो नमः बालकेभ्यः। अद्य अहम् एकां लघुकथां श्रावयामि। अस्य शीर्षको वर्तते दशमः त्वम् असि इति। एकदा 10 बालकाः स्नानाय नदीम् अगच्छन्। ते नदीजले चिरं स्नानम् अकुर्वन्। ततः ते तीर्वा पारङ्गताः। तदा तेषां नायकः अपृच्छत्, अपि सर्वे बालकाः नदीम् उत्तीर्णाः? तदा कश्चित् बालकः अगणयत्, 1 2 3 4 5 6 7 8 9 इति। सः स्वं न अगणयत्, अतः सः अवदत्, 9 एव सन्ति, 10मः नास्ति। अपरः अपि बालकः पुनः अन्यान् बालकान् अगणयत्, तदापि 9 एव आसन्। अतः ते निश्चयम् अकुर्वन् यत् 10मः नद्यामग्नः। ते दुःखिताः तूष्णीम् अतिष्ठन्। तदा कश्चित् पथिकः तत्र आगच्छत्। सः तान् बालकान् दुःखितान् दृष्ट्वा अपृच्छत्, बालकाः, भो बालकाः, युष्माकं दुःखस्य कारणं किम्? बालकानां नायकः अकथयत्, वयं 10 बालकाः स्नातुम् आगताः। इदानीं 9 एव स्मः। एकः नद्यां मग्नः। पथिकः तान् अगणयत्। तत्र 10 बालकाः एव आसन्। सः नायकम् आदिशत्, त्वं बालकान् गणय। सः तु 9 बालकान् एव अगणयत्। तदा पथिकः अवदत्, 10मः त्वमसि इति। तदा पथिकः अवदत्, 10मः त्वम् असि इति। तत् श्रुत्वा प्रहृष्टाः भूत्वा सर्वे गृहमगच्छन्। अस्तु, धन्यवादाः। अहो, मनोरञ्जनी एषा कथा। प्रियाः श्रोतृवृन्दाः, अग्रिमः प्रभागो अस्ति एकं भारतं श्रेष्ठं भारतम् इति, यस्मिन् प्रभागे नानाविधवाक्यानि ऐक्यभावयुतासु भाषासु प्रस्तूयते अस्माकं सहयोगिना पुरुषोत्तम शर्मणा। प्रथमं वाक्यमस्ति, अभिज्ञान शाकुन्तलम संस्कृत साहित्यस्य प्रसिद्धं नाटकम् अस्ति। हिंदी में अभिज्ञान शाकुन्तलम संस्कृत साहित्य का प्रसिद्ध नाटक है। भोजपुरी में अभिज्ञान शाकुन्तलम संस्कृत साहित्य के प्रसिद्ध नाटकः। द्वितीयं वाक्यमस्ति, अभिज्ञान शाकुन्तलम महाकाव्येः। द्वितीयं वाक्यम् अस्ति, अभिज्ञान शाकुन्तलम महाकवेः कालिदासस्य रचना अस्ति। हिंदी में अभिज्ञान शाकुन्तलम महाकवि कालिदास की रचना है। भोजपुरी में अभिज्ञान शाकुन्तलम महाकवि कालिदास की रचना है। तृतीयं वाक्यमस्ति, अस्मिन् नाटके 7 अंकाः सन्ति। हिंदी में इस नाटक में 7 अंक हैं। भोजपुरी में ये नाटक में 7 गो अंक बा। अहो, सम्यक् भवते साधुवादाः। प्रियाः श्रोतारः, आगता खलु गमनवेलाधुना, किन्तु आगामी सप्ताहे पुनर्मेलिष्यामः इति अस्ति मे वचनम्। तावत्पर्यन्तं भवन्तः सर्वे स्वीय जिज्ञासां प्रतिपुष्टि प्रक्रियाम् अस्मभ्यं प्रेषयितुं शक्नुवन्ति। अस्माकं ईमेल सङ्केतो वर्तते nsdsanskrit@gmail.com इति। नमो नमः।